నారాయణీయం ప్రార్థనా శ్లోకాలు. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. గజాననం భూతగణాధిసేవితం కపిత్తజంబూఫలసారభక్షితం ఉమాసుతం శోకవినాశకారణం నమామి విఘ్నేశ్వరపాదపంకజం. గురుబ్రహ్మ గురుర్విష్ణుర్గురుర్దేవో మహేశ్వర గురుః సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీగురవే నమః. సరస్వతీ నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా. అన్నపూర్ణే సదాపూర్ణే శంకరప్రాణవల్లభే జ్ఞానవైరాగ్యసిద్ధ్యర్థం భిక్షాం దేహి చ పార్వతీ. మాతా చ పార్వతీ దేవీ పితా దేవో మహేశ్వరः. బాంధవः శివభక్తాశ్చ స్వదేశో భువనత్రయం. శృతిస్మృతిపురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాదశంకరం లోకశంకరం. పీతాంబరం करविराजितशङ्खचक्रा कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशम् आनिशं हृदि भावयामि. नारायण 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 गुरुवायूरप्प हरे गुरुवायूरप्प. नारायण नारायण गुरुवायूरप्प हरे गुरुवायूरप्प. नारायण नारायण गुरुवायूरप्प हरे गुरुवायूरप्प. नारायण नारायण गुरुवायूरप्प. నారాయణీయం మొదటి దశకం. సాంద్రానందావబోధాత్మకం అనుపమిదం కాలదేశావధిభ్యాం నిర్ముక్తం నిత్యముక్తం నిగమశతసహస్రేణ నిర్భాస్యమానం అస్పష్టం దృష్టమాత్రే పునరురుపురుషార్థాత్మకం బ్రహ్మతత్వం తత్తావద్భాతి సాక్షాత్ గురుపవనపురే హంత భాగ్యం జనానాం. ఏవం దుర్లభ్యవస్తున్యపి సులభతయా హస్తలబ్ధే యదన్యత్ తన్వా వాచా ధియా వా భజతి బత జనః క్షుద్రతైవ స్ఫుటేయం. ఏతే తావాద్వయంతు స్థిరతర మనసా విశ్వపీడాపహత్యై నిశ్శేషాత్మానమేనం గురుపవనపురాధీశమేవాశ్రయామః. సత్వం యత్తత్పరాభ్యాం అపరికలనతో నిర్మలం తేన తావత్ భూతైర్భూతేంద్రియైస్తే వపురితి బహుశః శ్రూయతే వ్యాసవాక్యం. తత్స్వచ్ఛత్వాద్యదచ్ఛాదిత పరసుఖచిద్గర్భనిర్భాసరూపం తస్మిన్ ధన్యా రమంతే శృతిమతిమధురే సుగ్రహే విగ్రహే తే. నిష్కంపే నిత్యపూర్ణే
निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावळी सुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजा भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्याः संशुद्धमं संकमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रदाराधरा ललितकलायावलीकेलिकारम् लावण्यस्यैकसारम् सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिस्सङ्कलीलानिलयनम् अमृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथा कष्टा ते सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजिता मया नैव मद्याभिजाने नो चे जीवाः कथं वा मधुरतरमिदं त्वद्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्भोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानन् अप्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं सक्रवाटीद्रुमम् अभिलषति व्यर्थमर्थे व्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्याद्दिशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनाः स्फीतभाग्या स्वं चात्मा रामा ये वेत्यतुलगुणगणाधारसौरे नमस्ते ऐश्वर्यं शङ्करादीश्वरा विनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन्मुरहरा भगवच्छब्दमुख्याश्रयोऽसि गोपिका जीवनस्मरणं गोविन्द गोविन्द నారాయణీయం రెండవ దశకం సూర్యస్పర్ధి కిరీటమూర్ధ్వతిలకా ప్రోద్భాసి ఫాలాంతరం కారుణ్యాకులనేత్రం ఆర్ద్రహసితోల్లాసం సునాసాపుటం गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटला श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तमा महारत्नाङ्गुलीयाङ्किता श्रीमद्बाहुचतुष्कसङ्गता गदा सङ्खारि पङ्केरुहां
काञ्चित् काञ्चन काञ्चिलाञ्छितलसात् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदाम् मूर्तिं तवातिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितम् सम्मोहनं मोहना कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरम् त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकम् पुष्णाति विष्णो विभो तत्तादृज्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञका प्रेमस्थैर्यमया दचापलबला चापल्यवातोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयम् परेष्वस्तिरे अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तना रसासक्ता हि भक्ता जना स्तेष्वेषा वससि स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोज्ञता न वा सुधा निष्यन्दसन्दोहनम् त्वद्रूपं परचिद्रसायनमयम् चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरै आनन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयाद्भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैः लभ्या रमावल्लभा निष्कामं नियतस्वधर्मचरणम् यत्कर्मयोगाभिधम् तद्दूरेत्यफलं यदौपनिषदः ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान् आचर्य निर्यन्मला बोधे भक्तिपथे तवापि उचितता मायान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कधारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी अक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदा प्रेम प्रौढिरसार्द्रता द्रुततरम् पातालयाधीश्वरा
गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायणीयं मूडव दशकं। पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरदा कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽपि अनासक्तं चित्तं भवति बत विष्णो कुरु दयां भवत्पादाम्भोजस्मरणरसिको नामनिवहान् अहं गायं कुहचना निवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमना दशा नाम कियती न के लोकेऽस्मिन्ननि समये शोकाभिरहिता भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्ति सस्वैरं सततपरिनिर्भातपरचित् परमानन्दाद्वैतप्रसरा परिमग्नाः किमपरम् भवद्भक्तिः स्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचो भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमधते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिव्याधि प्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्च द्रोमाञ्चो गलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीशत्वयि खलु पराञ्चोऽपि सुखिनो भवस्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदा गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमना किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लुप्ते पादे वरदा तव नेष्यामि दिवसान् यथाशक्तिव्यक्तं
नतिनुति निषेवा विरचयन् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायणीयं 4వ दशकम् कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया सुतव तुष्टिमाप्नुयां ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनम् पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्या स्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतो धारयेमधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरम् त्वद्वपुः सुचिरशीलनावसात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायका आश्रिताः पुनरतः परिच्युतौ आरभे महिषधारणाधिकम् इत्थमभ्यसननिर्भरोल्लसात् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम सुखनारदादिवत् त्वत्समाधिविजये तु यः पुनः अंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नयासनैः लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धता सार्धमेव करिणैर्निरीयते अग्निवासरवळर्क्षपक्षगैः उत्तरायणजुषासदैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथमहरालये यदा शेषवक्त्रदहनोष्मणाध्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदे धवावसन् प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरापि मुच्यते संविभिद्य जगदण्डमोजसा तस्य क्षितिपयो नलोनिला द्यो महत्प्रकृतिसप्तकावृतिः तत्तदात्मकतया विसंसुखी याति ते पदमनावृतं विभो अच्छिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायणीयं 5వ दशकम् व्यक्ताव्यक्तमिदं न किञ्चित् अभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयं नो मृत्युश्च तदामृतं च समभूनाहो न रात्रेः स्थितिः तत्रैकस्त्वमशिष्यथाः किल
परानन्दप्रकाशात्मना कालः कर्मगुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषी त्वयि तदा निर्लीनता माययुः तेषां नैव वदन्त्यः सत्त्वमयि भो शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं तद्विपरार्थकालविगतावीक्षां शिश्रुक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायतः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बितो विविश्यवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वम् असृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानं स्वयं जीवेऽस्मिन् खलु निर्विकल्पम् अहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकम् अहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिबहुलम् विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिको भूयस्त्रैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियं मानिनो कृता दिशा वातार्कपास्यस्विनो वह्नीन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिला चित्ताख्यवृत्त्यन्वितं तच्छान्तः करणं विभो तव बलात् सत्त्वां सम एवासृजत् जातस्रैजसतो दशेन्द्रियगणा सत्तामसां सात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दात् व्योमततः ससज्जिता विभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनात् आद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तद्धेन्द्रियगणा देवाश्च जाताः पृथज् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुतगुणा तत्त्वाद्यमोऽन्याविशं चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं यथाह अण्डं तत्खलु पूर्वसृष्टिसलिले अतिष्ठः सहस्रं समाः निर्भिन्दन्न कृदाः चतुर्दशः जगद्रूपं विराडाह्वयं साहस्रैः करपादमूर्धनिवहै निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपासा मां त्रायस्व सर्वामयात् गोपिका जीवनस्मरणं गोविन्द गोविन्द।